नस्य मे सदास्तु सामञ्जुलमङ्गलप्रदा नान्या स्पृहा रघुपते हृदये स्मदीये सत्यं वदामि च भवानखिलान्तरात्मा भक्तिं प्रयच्छ रघुपुङ्गवनिर्भरां मे कामादिदोषरहितं कुरु मानसञ्च माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वमे रामचन्द्रो दयालु नान्यं ज्ञानेनैव ज्ञानेन जानामि। ओंकारप्रौढमूलः तमपदसहितश्छन्दविस्तीर्णशाखो ऋक्पत्रः सामपुष्पो यजुरधिकफलोऽथर्वगन्धं दधानः यज्ञच्छाया समेतोद्विजमधुपगणैः सेव्यमानः प्रभाते मध्ये सायन्त्रिकालं सुचरितचरितः पातु नो वेदवृक्षः धर्मस्य धर्मस्य विश्वेषां